मानो मर्त्यं मर्त्यो जो हवीमि जातवेदो जिषो अस्माशुधे प्रजाभिरग्ने वृदत्वमस्याम् यस्मै त्वं सुकृते जातवेदौ लोकमग्ने अनुभवत्योरो अश्विनकंसपुत्रिणं वीरवन्तं गोमन्तकं रजिन्नहते स्वस्ति नर्य प्रजां मे गोपायाय जीवते जानां जनिष्यमानां च अमृते सत्ये प्रतिष्ठिताम् सुत्रामानं पृथिवीं जामलेहसकंसशर्मानमदितिकं सुप्रणीतिम् दैवेर्नाभग्रस्वरित्रामनागशमश्रवन्ति मारुहारिहेमा स्वस्तये शतायुधाय शतवीर्याय शतोरायभिमाधिशाहे शतयो नः शरदोदितारिन्द्रो ने शतति दुरितानि विश्वा दक्षिणावतामिति मानि चित्रा दक्षिणावतां दिवि सूर्यासः दक्षिणावन्तो अमृतम् अजम् भजन्ते दक्षिणावन्तः प्रतिरन्तायुः भद्रं कर्णे विशृणयाम देवाः भद्रं पश्येमाख्यभिर्यजत्रा स्थिरैरङ्गैस्तनोभिः व्यशेम देवहिनय्यरायुः शतमिन्न शरदो अन्तिदेवायत्रा नश्चक्राजरसन्तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीर्षदार्गन्दोः अदितिर्जोरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजनामदितिर्जातमदितिर्जनित्वम् यः पुण्यन्नक्षत्र तद्भक्तुर्वेदोऽवव्यशम् यदा वै सूर्य उदेति अधनक्षत्रन्नैति यावति तत्र सूर्यो गच्छेत् यत्र जघन्यम् पश्येत् तावति गुर्वेदयत्कारे स्यात् पुण्याः एव कुरुते मुहज पूर्वोक्तेवङ्गनविशेषणविशिष्टायाम् अस्याम् शुभतिथो अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपते पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य परव्यूह विभवाम् दर्यामे अर्चास्वरूपिणः श्रीभूनीलासमेतस्य श्रीकल्याणवेङ्कटेश्वरस्वामिनः प्रीत्यर्थम् वसन्तोत्सवकर्मणे कर्म करिष्यमाणः प्रथमदिने माध्याह्नकाले स्वामिनः विशेषस्तमनकर्म करिष्यमाणः दव्यशुत्यर्थम् मण्डपशुत्यर्थम् सर्वोपकरणशुत्यर्थम् शुद्धि पुण्याह वाचनकर्मणे पुण्याहम् भवन्तो पुण्याहम् कर्मणोऽस्तु पुण्याहम् कर्मणोऽस्तु पुण्याहम् कर्मणोऽस्तु वृद्धश्रवाः स्वस्ति नः पोषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ भूः अद्य पूर्वोक्तेवङ्गनविशेषणविशिष्टायाम् अस्याम् शुभतितो अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनीलासमेतस्य श्रीकल्याणवेङ्कटेश्वरस्वामिनः प्रीत्यर्थम् त्रिदिनाद्वरप्रयुक्ता वसन्तोत्सवकर्म करिष्यमाणः प्रथमदिने माध्याह्नकाले स्वामिनः उष्णतापनिवारणार्थम् स्वामिनः विशेषतः वसन्तोत्सवकर्म करिष्यमाणः विशेषस्तमनकर्म करिष्यमाणः द्रव्यशुत्यर्थम् मण्डपशुत्यर्थम् सर्वोपकरणशुत्यर्थम् शुद्धि पुण्याः वाचनकर्मणे पुण्याहम् स्वस्तिम् भवन्तो प्रभवन्तो कर्मणे स्वस्ति स्वस्तिम् भवन्तो प्रभवन्तो कर्मणे स्वस्ति भवन्तो प्रभवन्तो कर्मणे स्वस्ति महवीर्नमसोपसत्याम् मित्रम् देवम् मित्रधेयन्नास्तु अनुराधानविधा वर्धयन्तः शरणं देवेम शरदस्वीराः त्रीणि त्रीणि वै देवानाम् रुद्राणि त्रीणि छन्दागंसि त्रीणि श्रवणानि त्रय इमे लोकाः वृद्ध्यामेव तद्वीर्येषु लोकेषु प्रतिष्ठति ॐ भूहज पूर्वोक्तेवङ्गनविशेषणविशिष्टायाम् अस्याम् शुभतिथो अस्य देवदेवस्य भगवतो नारायणस्य अखिलहेज प्रत्यनीककल्याणगुणाकरस्य अवाप्तसमस्तकामस्य निखिलजगदुद्भवस्थिति सर्वसंहारकारणस्य सर्वकैङ्कर्याणुरक्त भुजगशयिनशायिनः सर्वज्ञस्य सर्वशक्ते सर्वनियामकस्य श्रीभूनीलाकरकमलसंवाह्यमान चरणनलिनजुगलस्य श्रीवैखानस प्रशंसमान
पंचविध व्यूहात्मकस्य साधु जप प्रार्थना सार्थकीकरण चरण वैभवोद्भासितस्य सेव्यमान मुनिजन हृदयारविन्द निवात रसिकस्य भगवतः श्रीभूनीला समेतस्य श्री कल्याण वेंकटेश्वर स्वामिनः प्रीत्यर्थं त्रिदिनात्मक प्रयुक्त वसंतोत्सव कर्म करिष्यमानः प्रथम दिने माध्यान काले स्वामिनः विशेषतः उष्णताप निवारणार्थ विशेष स्नपन कर्म करिष्यमानः द्रव्य शुद्ध्यर्थं मंडप शुद्ध्यर्थं सर्वोपकरण शुद्ध्यर्थं शुद्धि पुण्याहवाचन कर्मणे पुण्याहं वृद्धिं भवन्तो प्रबन्धो कर्मरध्यतां भवन्तो प्रबन्धो कर्मरध्यतां भवन्तो प्रबन्धो कर्मरध्यतां पुण्याहं समृद्धिः आपोहिष्ठामजो भवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वश्यवतमार्हस्तस्य भादियते हनः उषदीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जन्वथा आपो जन यथा जनः हिरण्यवर्णा शुचयः पावकाय सुजातः कश्यपोजास्विन्दः अग्नेया गर्भं दधिरे विरूपास्तानावश्यग्रस्याना भवन्तु या सागो राजा वर्ण जाति मध्याम देवादि विकृण्वन्ति भक्षया अंतरिके बहुधा भवन्ति या पृथिवीं वजहानन्द शुक्रास्तान आवश्यग्रस्यो न भवन्तु शिवेन मा चक्षुषा पश्यवा पश्यवया धनवा वस्पृहदत्वजं मे सर्वागम् अग्नेगम् रप्सुषदो हवे वामजिवर्चो बलमोजो निधत्ता यदरः संव्रजति रहावन तदा हते तस्मादारद्यो नाम स्थरावो नामानि सिन्धवः यत्प्रेषिता वरुणेन दाश्रीभगम् समवल्गता तदाप्नोरिन्द्रो वोजतेस्तस्मादावो अनुस्तन अपगामग्रश्यन्दमानावीवरतवो हिमो इन्द्रावश्यक्तिभिर्देवेस्तस्माद्वार्नामवो हिको एको देवाप्यतिष्ठस्यन्दमाना यदा वशा उदानिहर्महेरिजतस्मादुदकमुच्यते आवो भद्राघृतमिलाप आशुरग्ने सोमो बिभ्रत्या भैत्ताः तीव्रोरसोमधुपचामरङ्गमामा प्राणेन सह वत्यसागन्य आदिपश्याम्युतवा शृणोम्यामाघोषो गच्छति वाग्नासाम् मन्ये भेदानो अमृतस्य दर्हि हिरण्यवर्णातृपय्यदावः आपोहिष्ठामयो भवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वश्यवतमोरहस्तस्य भार्यते हनः शरीरिव मातरः तस्मारङ्गमामभोजस्य क्षयाय जन्वथा आपो जन यथा जनः निविश्रय स्वान्तरिक्षे यतस्य पृथिव्याम् भव ब्रह्मवर्चसमधि ब्रह्मवर्चसा जत्वा पवमानस्य वर्जनः पवित्रेण वितर्हणिः यः पोदाशपुरः पवित्रवद पवित्रेण पुनाहिमा शुक्रेण रेवदीद्य अग्ने कृत्वा कृतोगुरन यत्ते पवित्रमत्यषि अग्ने विददमन्तर ब्रह्मदेन वहीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्मेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु माम् प्राजापत्यं पवित्रा शतोऽध्यामगो हिरण्मयो तेन ब्रह्मविदो वयो पूर्वं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनादो सोमस्वस्त्यावरणः समेच्य यमो राजा प्रवृणाभिः पुनादो मा ज्ञातवेदामोर्जयन्त्या पुनादो तते प्राच्यान्हि देवार्त्विजो मार्जयन्तान् दक्षिणाजान् ऋषिमासाः पितरो मार्जयन्ताम् प्रतीच्यान्निषि गृहाः पशवो मार्जयन्तामुदेत्याम् निश्याभ ओषधयो वनस्पतयो मार्जयन्तामूर्ध्वाजाम् निषयज्ञः संवत्सरो यज्ञपतिर्मार्जयन्तामदोधराधरैर्नागेभ्यो मार्जयन्ताम् अस्तोऽश्वे प्रतिजानी ह्यस्मान् स्वावेशो नमेव भवानः यत्त्वे महे प्रतितन्नो जुषस्वशन्न एधिद्विपदे सञ्चतुष्पदे
आस्तोष्पदे षड्वजा सगो सदा ते सक्षेम हिरण्वजा गातुमत्या आवह क्षेम उदजो गेवरन्नो जूजम्बाद स्वस्तिभिः सदा नः मेवं शुभम् सर्वोपचारान् समर्पयामि स्वामिनः द्रव्याप्तिनं करिष्ये ॐ शुचे वाहव्यामलदशुचे नागुं शुचिगुं हिराम् यद्भरगो शुचिभ्यः हरेण सत्यप्रदायन्मानश्रयजपावकाः वृत्विजो होदारम् रत्नधातामम् मधुनि ऋग्वेदमावाहयामि जवस्तदेवो वस्तविदा प्रार्पयतु श्रेष्ठतमाय कर्मणे यजुर्वेदमावाहयामि देवैरभिष्टयापो भवन्तु वेदये शय्यारभिस्रवन्तु नः क्षीरे अथर्वणवेदमावाहयामि हरिद्रायाम् जातश्रिया निर्याय श्रियम्बयो जरितृभ्यो दधाति श्रियम्बसानामृतत्वमाजन्भवन्ति सत्या समिधामि तद्रो हरिद्रायाम् श्रियमावाहयामि मेलिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवे ब्रह्मवर्जसस्पितनाम् श्रोत्रम्यशर्मणः गन्धे पृथिवीमावाहयामि देवताभ्यो नमः आसनवाद्रियार्थमक्षिदाङ्गुर्भ्यामर्पयामि गन्धान् धारयामि तिरु శ్రియః కాంతాజ కళ్యాణ నిధజే నిధజేర్ధినాం శ్రీవేంకట నివాసాజ శ్రీనివాసాజ తే నమః అస్యాం శుభతిదో అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీయఃపతేః పురుషోత్తమస్య శ్రీమతు అఖిలాండ కోటి బ్రహ్మాండ నాయకస్య శ్రీభూనీల సమేతస్య శ్రీ కళ్యాణ వెంకటేశ్వర స్వామినః ప్రీత్యర్థం వసంతోత్సవ కర్మ కరిష్యమానః ప్రథమదినే మాధ్యానకాలే స్వామినః విశేషతః స్వామినః ఉష్ణతాప నివారణార్థం విశేష స్నపనం కరిష్యమానః అస్య యజమానస్య గోత్రోద్భవస్య భగవత్ప్రీత్యర్థం లోకక్షేమార్థం స్వామినః విశేషతః వసంతోత్సవం ఆచార్య ముఖేన అహంకారయిష్యే సర్వం శ్రీ శ్రీనివాసార్పణమస్తు. పవిత్రం పాపనాశనం దేవకార్య సముద్భవం అస్మాదస్మాత్ శివం మే సుందరం పవిత్రం వేసుకోండి. అతశాంతిం ప్రయచ్చమే అక్షతల వాసం చూసి వెనక్కి వేసుకోండి. చెప్పండి. శ్రియః కాంతాయ కళ్యాణ నిధజే నిధజేర్ధినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః అస్యాం శుభతితో అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీయఃపతేః పురుషోత్తమస్య శ్రీభూనీల సమేతస్య శ్రీ కళ్యాణ వెంకటేశ్వర స్వామినః ప్రీత్యర్థం త్రిదినాద్వర ప్రయుక్త వసంతోత్సవ కరిష్ వసంతోత్సవం కర్మ
करिष्यमानः प्रथमदिने माध्यानकाले विशेषतः स्वामिनः स्नपनं करिष्यमानः सजमानसरेदलगोत्रोद्दोषरमणयनामदेश धर्मपत्न्यासः सपुत्रिकसभात्रसभान्धवसहस्रवर्ग क्षेमस्थैर्धैर्विजयवीर्य अभय आयुरारोग्यैश्वर्याभिरिच्छद्दं वसन्तोत्सवं चपण्डि वसन्तोत्सवं आचार्य मुखेन अहं कारयिष्ये सर्वं श्रीनिवासार्पणमस्तु विसर्जन चेसि सट्ल वेसेसुकोंडि आयुष्याभिवृद्धि Thank you.
అశ్వినోష్టమిషాన అమం మనిషాన సర్వం మనిషాన సహస్రతీరుణం దేవం విశ్వాక్షం విశ్వశంభువం విశ్వనారాయణం దేవమక్షరం పరమం ప్రభుం విశ్వద పరమం నిత్యం విశ్వనారాయణగు హరిం విశ్వమే వేదం పురుషస్తత్ విశ్వముపజీవతి పదం విశ్వసాత్మేశ్వరగు శాశ్వతగు శివమచ్యుతం నారాయణం మహాగ్నేయం విశ్వాత్మానం పరాయణం నారాయణ పరం బ్రహ్మతత్వం నారాయణ పరః నారాయణ పర జ్యోతిరా నారాయణ పర యచ్చగింద్రజగద్యస్మిన్ దృశ్యతే శ్రోజతే పివ అంతర్బహిస్సదం సర్వం వ్యాప్య నారాయణ స్థితః అనంతమవ్యయం కవి సముద్రేందం విశ్వగంభువం ఆత్మగోళప్రది హృదయం చాప్యతో ముఖం అదో నిష్టాభ్యముపరిష్టది హృదయం విశ్వసాయతనం మహత్ సందదగం శిలాభిత్యాగో దదన్ నిభం తస్సాందే సుశిరగం సూక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం తస్య మధ్యే మహానగ్నిర్విశ్వతో ముఖా సోత్ర భుక్ విభజం ఆహారమధర కవిః సంధాపయతి స్వం దేహమాపాదతలమస్తకం తస్య మధ్యే వన్నిశిఖా అనేజోర్ధ్వా వ్యవస్థితః నీరదోయమ్యుల్లేఖేభవర నీవారశోగవ తన్వి పీతభను మమ తస్యాశిఖాయ మధ్య పరమాత్మా వ్యవస్థితః స బ్రహ్మ సజీవ సేంద్ర సోక్షర పరమ స్వరాట్ హృదగం సత్యం వరం బ్రహ్మ పురుషం కృష్ణ పింగళం ఓర్ధ్వరూప విశ్వరూపాయ వై నమః ఓం నారాయణాయ విద్మహి వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ ఓం నారాయణాయ విద్మహి వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ విష్ణోర్నుగం వీర్యాణి ప్రవోచం పార్థివాని విమమే రజగోసిజోస్కభాయదుత్తరగో సధస్తం విజక్రమ త్రేధర విష్ణోరర విష్ణు పృష్టమధివి స్నత్రే విష్ణు సూరసివి ధ్రువమధివై నవమసి విష్ణవే త్వా తదస్య ప్రియమభివ నరోజత్ర దేవయవ మదంతి గురుక్రమస్య దహి బంధురి విష్ణు పదే పరమే మద్భవ సహ ప్రదద్విష్ణస్త వీర్యాయ మృగాన భీమః కుచరో గిరిష్ఠ యస్సరిషు త్రిషు విక్రమణేషు అధిక్షియంతి భువన విశ్వా పరో మాత్రజాతనువా వృధాన నదే మహిత్వమన్వస్నువంతి ఉభే దేవిత్మ రజసీ పృథౌ విష్ణో దేవత్వం పరమస్య విత్సే విచక్రమే పృథివీ మేష ఏతా క్షేత్రాజ విష్ణు దశస్యన్న ధృవాదో అస్య గీరజో జన గురుక్షిరిగం సుజని మజకార త్రిదేవ పృథివీ మేష ఏతా
विचक्रमे शतर्चसम् महित्वा प्रविष्णुरस्तु तवीजान् नाम अतो देवान्तु न यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामपि इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समोढमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अजाभ्यः ततो धर्माणि धारयन् विष्णा कर्माणि पश्यत यतो भ्रतानि पस्पशे इन्द्रस्य युज्य सखा तद्विष्णो परमं परगो सदा पश्यन्ति सूरजः दिवे वचक्षुरततम् तद्विप्रथो विपन्यवो जागृपादुम् धस्समिन्धते विष्णोर्यत्परमम् पदम् हिरण्यवर्णम् हरिणीम् सुवर्णरजतस्रज चन्द्राम् हिरण्मये लक्ष्मीम् जातवेदो महावह ताम् आवह जातवेदो लक्ष्मीमनुभगामिनी यस्याम् हिरण्यम् विन्दे जङ्गा स्वम् पुरुषानहम् अश्वपूर्वम् रथमध्यम् हस्तिनादम् प्रबोधिनी सृजन् देवीमुपक्वजे श्रीर्मा देवीर्जुषता कान्तोऽस्मिता हिरण्यप्रा आर्द्रम् ज्वलन्तीम् तृप्ता तर्पयन्तीम् पत्ने स्थिता पद्मवर्णम् स्वामिहो भक्वजे श्रियम् चन्द्राम् प्रभात यशसा ज्वलन्तीम् श्रियम् लोके देव दुष्टामुदारा ताम् पत्निनीमि शरणमहम् ब्रवद्ये लक्ष्मीर्मे नश्यता त्वाम् वृणे आदित्यवर्णे तपसोधि जातो वनस्पति वृक्षोद बिल्वः सफलानि तपसानुदन्तु मायान्तराजाद्यभाष्या अलक्ष्मीः उपैतु मान् देवतः किमनिना सह प्रादुर्भूतात्मिराष्टे कीर्तिवृद्धिम् ददातु मे क्षुप्तिपादामलाञ्जेष्टामलक्ष्मी नाशयाम्यहम् अभूतिमदमृद्धिञ्ज सर्वान् निर्णत मे गृहात् गन्धद्वारान् दुराधर्ष नित्यपुष्ठाम् करीषिणी ईश्वरीगुम् सर्वभूत त्वामिह भक्वजे श्रियम् मम गूतिम् भज सत्यमधीमहि पशूना रूपमन्यत्यमहि श्रीश्रयताम् यशः कर्दमेन प्रजा भूतमहि सम्भव कर्दम सृजम् वासज मे कुले मातरम् पद्ममालिनी आपसृजन्तु स्निग्धा निजग्ले वसमे गृहे निच देवी मातरम् श्रियम् वासज मे कुले आद्रम् यष्करिणीम् पुष्टिम् सुवर्ण हेम मालिनी चन्द्राम् हिरण्मयीम् लक्ष्मी जातवेदमावह आर्द्रम् पुष्करिणीम् पुष्टिम् सुवर्ण हेम मालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मी जातवेदमावह ताम् महावह जातवेदो लक्ष्मी मनभगामिनी यस्याम् इर प्रभूतङ्गावो स्वन्दे जम्बुरुजानहम् आदेव्ये च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी चोदजात् महादेव्ये च विद्महे विष्णुपत्ने धीमहि तन्नो लक्ष्मी प्रचोदजात् भूमिर्भो द्योर्वरिणान्तरिक्षम् महित्वा उपास्थे देव्यभिरे निमन्नारमन्न
యజదే ఆజంగౌ వృష్ణిరక్రమే దశనం మాతరం పునః పితరం చ ప్రజన్ సువాహ త్రిగోషధామవిరాజతి వాగ్భదంగాజతిష్ణిజే ప్రత్యస్య వహద్యుభిః హాస్య ప్రాణాపానద్యందస్య రతిరోజన వేక్ష్యన్మహిష సువాహ క్రుద్ధ పరోపమన్యనాజవర్త్య సుకల్పమగ్నే దత్తవ పునస్తో దీపయామసీ యత్తే మన్యుపరోప్తస్య పృథివీ మనుదధ్వదే ఆదిత్యా విష్ణే దేవ తదవస్య సమాభరన్ మేలిని దేవీ వసుంధరాస్య వసుధా దేవీ వాసవీ బ్రహ్మవర్చత పితృణ శ్రోత్రం చక్షుర్మనః దేవీ హిరణ్యగర్భిణి దేవీ సోదరీ అదనే సత్యాజనే సీత సముద్రవతి సావిత్రి నో దేవీ మహ్యంగి మహాధరణి మహాజ్యదిష్ట శృంగే శృంగే యజ్ఞే యజ్ఞి విభీషణీ ఇంద్రపత్నీ వ్యాపిని దురదరినిహ వాయుమతి జలజయని శ్రీయంధారాజ సత్యం దోపరిమేదిని సోపరి ధత్తంగాజ విష్ణుపత్నీ మహీం దేవీ మాధవీ మాధవ్రిజ లక్ష్మీ ప్రియసఖీం దేవీ నమామ్యచ్యుత వల్లభా ధనుర్ధరాజీ విద్మహే సర్వసిద్ధీ చ ధీమహీ తన్నో ధరా ప్రచోదయ శృణ్వంతి శ్రోణమృతస్య గోపా పుణ్యామస్య ఉపశృణ మహీం దేవీం విష్ణుపత్నీ మయూర్య ప్రతీతి మే నాగం హవిజామహ త్రేధా విష్ణుర్గాయ విచక్రమే మహీం దివం పృథివీ అంతరిక్షం శ్రవణే శ్రవ ఇచ్చమానా పుణ్యజ్ఞ శ్లోక యజమానాయ గణపతీ ఘృణాహి ధృతవతీ పయస్వతిరంతిరాజానో అస్తు ధ్రువాదిజాం విష్ణుపత్య ఘోర శేషానా సహసోజ బృహస్పతిర్మాతరి స్వాదవాయు సంధువానా వాత అభినో గృణంతు విష్ణంభో దివో ధరుణ పృథివ్యా అశేష న జగతో విష్ణుపత్నీ సన్నో మిత్ర సంవరుణ సన్నో భవత్పరిజమ సన్న ఇంద్రో బృహస్పతి సన్నో విష్ణురుక్రమ నమో బ్రహ్మణే నమస్తే వాయో త్వమేవ ప్రత్యక్షం బ్రహ్మతి త్వామేవ ప్రత్యక్షం బ్రహ్మ వదిష్యామి ఘృతం వదిష్యామి సత్యం వదిష్యామి తన్మామవతు తద్వక్తారమవతు అవధు మా అవధు వక్తారం ఓం శాంతి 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 సన్నో మిత్ర సంవరుణ సన్నో భవత్పరిజమ సన్న ఇంద్రో బృహస్పతి సన్నో విష్ణురుర నమః నమో బ్రహ్మణే నమస్తే వాయో త్వమేవ ప్రత్యక్షం బ్రహ్మాది త్వమేవ ప్రత్యక్షం బ్రహ్మవాదిశం కృతమవాదిశం సత్యమవాదిశం తన్మామావీత్ తద్వక్తారమావీత్ ఆవీన్మాం ఆవీత్ వక్తారం ఓం శాంతి శాంతి శాంతిః సహనావవతు సహనో భునక్తు సహ వీర్యం కరవావహై తేజస్వినీతమా విద్విషావహై ఓం శాంతి శాంతి నమో భాషే జాచోదిత జాచానుదిత తస్యై
नमो नमो वाजे नमो वाजे नम ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामृषजो मन्त्रकृतो मन्त्रपतयः पराधुर्माहं ऋषीन् मन्त्रकृतो मन्त्रपति पराधां वै प्रदेवीं वाजमुद्यातकं शिवामदस्तान् जुष्टान् देवेभ्य शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रस्य सूर्यस्य शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तरणं मे प्रजाजे पशूनां भोजादुपस्तरणमहं प्रजाजे पशूनां भोज सम्प्राणापानो मृत्योर्मपतं प्राणापानौ मामाहातिष्ठं मधुमरिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाजमुद्यातकं शुश्रूषेण्याम् मनुष्ये ह्यस्तं मादे अवन्तु स्वभारे पितरोऽनुमदन्तु ॐ शान्ति शान्तिः शन्नो वाद पवदरि प्राशन्न तपतु सूर्यः अहानि सम्भवन्तु न सगं रात्रि प्रतिधीयत शमुषानव्यच्छदुषमादित्य उदेतु न शिवानः सन्दमा भवतु मृडी गादरस्वती मा देव्योमसन्दृशे इदाजिवास्त्वधिवास्तु मध्वास्तु मन्दो भुजास्ममावास्तु चिस्मयवास्तु सभुजाद्योऽस्मान् द्वेष्टियं च वयं विष्मः प्रतिष्ठादिप्रतिष्ठावन्तो भुजास्ममाप्रतिष्ठाजाच्छिस्मयप्रति सभुजाद्योऽस्मान् च वयं विष्मः आवादवाहि भेरजं विवादवाहि यद्रपः त्वगं विश्वभेरजो देवाना दूतैय वा विमो वा तु वा सिन्धोरा परावतः दक्षं मे अन्य आवातु परा वादु यद्रवः यथतो वादते गृहे मृतस्य ततो नो देहि जीवते ततो नो देहि भेदजं ततो नो महावहवत आवातु भेषजं शम्भो मजो भूर्णो हृते प्रणाजोगुञ्चितारिषत् इन्द्रस्य गृहोदिदन्द्वा प्रपद्ये स गुस्साह सहजन्मे अस्ति तेन भू प्रपद्ये भुव प्रपद्ये सुभ प्रपद्ये भूर्भुव दुव प्रपद्ये वाजुं प्रपद्येन देवतां प्रपद्ये स्म नमघणं ये प्रजापतेर्ब्रह्मगो ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरम् दग्नजः पर्वतास्वजजावाद स्वस्ति मान्तजास्वस्या स्तिमानचाणि प्राणापानो मृत्योर्मापातम् प्राणापानो मामाः मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो मयि मेधा मज प्रजा मजेन्द्र इन्द्रियं ददातु मजि मे मज प्रजा मयि सूर्य भ्राजो ददातु द्विभिरक्तिभि परिपादमस्मा हरिष्ठेभिरश्विना सौभगेभिः तन्नो मित्र वरुणो मामहन्त मदिदे सिन्धु पृथिवी उदत्यौः प्रजानश्चित्र आभुवदोति ृतस्वा सद्यो मदनमिष्टोमदन्धः क्रीडाजिदारुजेवसुणः सखीनाम विदाय द्रोण शतं भवः सूतिभिः
वयस्वर्ण उपते दुरिंद्रम ब्रज मे धारुषयो अबद्धान्तमोर्णो हि पूर्तिजक्षुर्मध्यस्मान्निदजेमबद्धाने सन्नादेवेरभिप्रजापो भवन्तु वीतये सञ्जारभिस्रवन्दुनाः ईशानावारजाणां क्षयन्ति सर्षणीना अपोजादामि भेषजं स्वमित्रानापोषधयत्तन्तुतरमित्रास्मै भुजा सूर्यो अस्मान् वेत्तिजं च भजन् विद्मः आपो हिष्टामजो भुव ऊर्जे दधातन महेरणाजक्षसे वस्यवतमोरधत्तस्य भाजयते हनः सदेव मातलः तस्मारङ्गवाम भोजस्य क्षजाय जिन्वथा आपो जनयथा जनः पृथिवी शान्ता साग्निना शान्ता सामे शान्ता ऋजगोषमजतु अन्तरिक्षगोषान्तं दद्वायुना शान्तं तन्मे शान्तगोषजगोषमजतु योश्शान्ता सादित्येन शान्ता सामे शान्ता ऋजगोषमजतु पृथिवी शान्तिरन्तरिक्षगोषान्तिर्द्योश्शान्तिर्दिशान्तिरवान्तरदिशान्तिर निश्चान्तिर्वाजुश्चान्तिरादित्यश्चान्तिश्चन्द्रमाश्चान्तिर्नक्षत्राणि शान्तिरापश्चान्तिरोषधजश्चान्तिर्वनस्पतजश्चान्तिर्गौश्चान्तिरजशान्तिरश्वशान्ति पुरुषश्चान्तिर्ब्रह्मशान्तिर्ब्राह्मण शान्तिर्मे स्तु शान्तिः सदाहगुंसान्त्य सान्त्यमश्यन्ति पदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः देहस्रेतपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्म एतानि तिष्ठन् धमनोत्तिष्ठन् त्वामागुश्रीत्यधृतिष्ठतपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्म एतानि मामाहातिषुः उदायुषा स्वायुषो दोटधीनागुण्डसेनोत्पद्यन्यद्यदुष्मेणोदस्तममृतागुम् अनु तच्छक्षुर्देवहितम् शुक्रमुच्छरद पट्येम शरद रतम् जीवेम शरद रतम् नन्दाम शरद रतम् मोदाम शतम् भवाम शरद शतगो शृणवाम शरद रतम् ब्रभ्रवाम शरद शतमदीधास्याम शरद रतम् ज्योत्यसूर्यम् दृशे उदगान् महतोर्णव समावृषभोलोहिताक्षसूर्यविपश्यन् मनता पुनातु ब्रह्मणस्योदन्यसि ब्रह्मणानि ब्रह्मणावपनमसि धारितेयम् पृथिवी ब्रह्मण महीधारितमेनेन महदन्तरि चन्दिबन्धाधार पृथिवी गोसदेवान् यदहं वेद तदहं धारयाणि मामद्वेदोऽधिविस्रजते मेधामनीचे मावितदागुं समीचे भूतस्य भौजत्यावरुत्ये सर्वमायुरजाणि सर्वमायुरजाणि आभिर्गेर्भरज ततो नमो नमः यज हरिभो वर्धमानः यदा स्तोत्रभ्यो महि गोत्रादिभोजिष्णभाजो अधदेश्याम ब्रह्म प्रवादिष्मतं महासीत् ॐ शान्ति ते शान्तिः शिक्षां व्याख्यास्यामः वर्णस्वराः मात्रबलं सामसन्धानः इत्युक्तस्येक्षाध्यायः सहनौ यजः सहनौ ब्रह्मवत्यतम् अथातः सगम्भित उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधि प्रथमध्यात्मम् थामः सगम्भिता इत्यासक्षते अथाधिलोकम् पृथिवी पूर्वरूपम् द्यौरुत्तररूपम् आगाधः सन्धि आजुःसन्धान इत्यधिलोकम् अथाधिज्योतिषम् अग्निः पूर्वरूपम्
Thank you.
लक्षसहस्रपाद सभूरिं विश्वतो वृत्वा यदन्नेनादिरोहति महिमा अतो पुरुषा पादोस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदये पुरुषः पुनः ततो विश्वं व्यक्रामते साधनानगणे अभि तस्माद्विराजजाजता विराजो अधिपूरुणः स जातो अत्यरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवाजज्ञमतन्वता वसन्तो अस्य वीराज्यम् ग्रीष्म युद्म शरद्ध सप्तास्यादन्वरिधरः त्रिसप्ततमिध कृताः देवाजद्यज्ञम् दन्वानाः अबध्नन् पुरुषम् वसु तं यज्ञम् बर्हिः प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अजजन्द साध्यारिषजस्य जे तस्मात् यज्ञाः सर्वहुताः संवृतम् मृषराज्यम् पशुग्रस्ताग्रेवयव्यान् अरण्यान् ग्राम्यास्सदे तस्मात् यज्ञाः सर्वहुतः ऋचः सामानिजज्ञिरे छन्दागुंसिजज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त भजदतः गावो हजज्ञिरे तस्मात् तस्मात् जाता अजावजः यत्पुरुषम् यदधो कदिधाव्यकल्पजन् मुखम् किमस्य कौ बाहु कावूरोपादा उच्छेदे ब्राह्मणो अस्य मुखमासीत् सर्वमेव तेन प्रोदि सर्व यजति हरि ओम।